तृतीयस्कन्धः अथ द्वितीयोऽध्यायः सेकेंड चैप्टर फ्रॉम श्लोका 16 मां केदयत्येतत् अजस्य जन्म विडम्बनं यद् वसुदेवगेः मां केदयत्येतजस्य जन्म विडम्बनं यत् वसुदेवगेः मां केदयत्येतजस्य जन्म विडम्बनं यत् वसुदेवगेः व्रजे च वासः हरिभयादिव स्वयं व्रजेश वासयिरिभयादिव स्वयं व्रजे च वासोरिभयादिव स्वयं व्रजेश वासो इभयादिव स्वयं व्रजेश वासो इभयादिव स्वयं पुराद्यवात्सीत् यद् अनन्तवीर्यः पुरात्यवासीतदनन्तवीर्यः पुरात्यवासीत्यदनन्तवीर्यः मां खेदयत्येतदजस्य जन्म विडम्बनं यत् वसुदेवगेः वृजं च वासौ अभयादिव स्वयं पुरात्यवासीत् अदनन्तवीर्यः दुनोति चेतः स्मरतो ममैतद् यदाह पादौ अभिवन्द्य पित्रोः ताताम्बकं साद् उरुशङ्कितानाम् प्रसीदतं नो कृत निष्कृतीनाम् को वा अमुष्याङ्घ्रिसरोजरेणुम् को वा अमुष्याङ्घ्रिसरोजरेणुं को वा अमुष्याङ्घ्रिसरोजरेणुं विस्मर्तुमीशीतपुमान् विजिघ्रन् विस्मर्तुमीशीतपुमान् विजिघ्रन् विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रूविटपेन भूमेः यो विस्फुरद्भ्रूविटपेन भूमेः यो विस्फुरद्भ्रूविटपेन भूमेः भारं कृतान्तेन तिरश्चकार भारं कृतान्तेन विरश्चकार भारं कृतान्तेन विरश्चकार को वा अमुष्याङ्घ्रिसरोजरेणो विस्मर्तुमीशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रुविटपेन भूमेः भारं कृतान्तेन निरश्चकार भारं कृतान्तेन तिरश्चकार भारं कृतान्तेन विरश्चकार भारं कृतान्तेन विरश्चकार दृष्टा भवद्भिर्ननुराजसूये वैद्यस्य कृष्णं विशतोऽपि सिद्धिः
सम्यग् योगेन कस्तद्विरहं सहित तथैव चान्ये नरलोकवीरा तथैव चान्ये नरलोकवीराः तथैव चान्ये नरलोकवीराः विसर्गम कड़याद तथैव चान्ये नरलोकवीरा तथैव चान्ये नरलोकवीरा तथैव चान्ये नरलोकवीरा ये आहवे कृष्णमुखारविन्दम् यहागवे कृष्णमुखारविन्दम् यहागवे कृष्णमुखारविन्दम् नेत्रैः पिबन्तो नयनाभिरामम् नेत्रैः पिबन्तो नयनाभिरामम् नेत्रैः पिबन्तो नयनाभिरामम् पार्थास्त्रः पूता पदमापुरस्य पार्थास्त्रपूताः पदमापुरस्य पार्थास्त्रपूताः पदमापुरस्य तदैव चान्ये नरलोकवीरा य आगवे कृष्णमुखारविन्दौ नेत्रैः पिबन्तो नयनाभिरामम् पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यातिशयस्त्यधीशः स्वाराज्यलक्ष्याप्तसमस्तकामः बलिं हरिद्भिश्चरलोकपालैः किरीटकोड्येडितपादपीठः तत्तस्य कैङ्कर्यबलं मृदान् वृतन्नः तत्तस्य कैङ्कर्यमलं मृदान्नः तत्तस्य कैङ्कर्यमलं मृदान्नः विग्लापयत्यङ्गयदुग्रसेनम् विम्लापयत्यङ्गयदुग्रसेनौ विक्लापयत्यङ्गयदुग्रसेनौ तिष्ठन्निषन्नं परमेष्टिधिष्ण्ये तिष्ठन्निषण्डौ परमेष्टिदिष्णे दिश्ये तिष्ठन्नि तिष्ठन्निष दिष्ण्ये दिष्ण्ये तिष्ठन्निषण्डौ परमेष्टिदिष्ण्ये न्यबोधयद्धेव निधारयेति न्यबोधयद्देव निधारयेदि न्यबोधयद्देव निधारयेदि तत्तस्य कैङ्कर्यमलं मृदान्नः विक्लापयत्यङ्गयदुग्रसेनौ
तिष्ठन् निषन्तं परमेष्टिदिष्ण्ये न्यबोधयद्देव निधारयेदि अहो बकीयं स्तनकालकूटम् अहोपरीयं समकालकूटम् अहोपरीयं समकालकूटम् जिगांसया पाययदप्यसाध्वी लेभे गतिं धात्र्युचितां ततोऽन्यम् संवादयानुं शरणं व्रजेम मन्ये सुरान् भागवतान्त्यधीशे मन्ये सुरान् भागवतांस्यदीशे मन्ये सुरान् भागवतांस्यदीशे संरम्भमार्गाभिनिविष्टचित्तान् सम्भ्रम्य मार्गाभिविनिष्टचित्ताम् सम्भ्रम्य मार्गाभिनिष्टचित्ताम् ये संयुगे चक्षततार्क्ष्यपुत्रम् ये संयुगे चक्षददाक्ष्यपुत्रम् ये संयुगे चक्षददाक्ष्यपुत्रम् अंसे तु नाभायुधमापतन्तम् मंसे सुनाबा अंसे अंसे सुनाबायुधमापदत्वम् अंसे सुनाबायुधमापदत्वम् मन्ये सुनाभायुधमापतन्तम् सुनाबायुधम् आपतन्तो मम अंसे सुनाबायुधम् आपतन्तो मन्ये सुरान् भागवतांस्य दीक्षे संभ्रम्भमार्गाभिनिविनिष्टचित्तान् ये संयुगे चक्षद साक्ष्यपुत्रौ अंसे सुनाबायुधम् आपतन्तौ वसुदेवस्य देवक्यां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याः शमजेनाभियाचितः ततो नन्दव्रजमितः पित्रा कंसाद्विबिभ्यता तदो नन्दव्रजमिदः मित्रा कंसात् बिभ्यदा तदो नन्दव्रजमिदः मित्रा कंसात् पित्रा कंसात् बिभ्यदा तदो नन्दव्रजमिदः पित्रा कंसात् बिभ्यदा एकादश समास्तत्र गूढार्चिः सबलो वसत् एकादश समास्तत्र कूटार्चि सबलो वसद् एकादश समास्तत्र कूडार्चिः सबलो वसद् तदो नन्दव्रजमिदः मित्रा कंसात्
पित्रा कंसात् बिभ्यदा एकादश समास्तत्र कूडार्चिः सबलो वसदे परितो वत्सपैर्वत्सान् चारयन् व्यहरद्विभुः यमुनोपवने कूजत् द्विजसङ्कुलिताङ्घ्रिपे कौमारीं दर्शयन् चेष्टा प्रेक्षणीयां व्रजौकसाम् कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां वृजौकसाम् कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां व्रजौकसाम् रुदन्निव हसन्मुग्ध बालसिंहावलोकनः रुदन्निव असन्मुग्ध बालसिंहावलोकनः रुदन्निव असन्मुग्ध बालसिंहावलोकनः कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां वृजौकसाम् रुदन्निव असन्मुग्ध बालसिंहावलोकनः स एव गोधनं लक्ष्म्या निकेतं सितगो वृषम् तारयन् अनुगान् गोपान् रणद्वेणुररीरमत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया विनोदत्तान् तान् बालक्रीडनकानिव लीलया वेणुदत्तांस्तान् बालक्रीडनकानिव लीलया वेणुदत्तांस्तान् बालक्रीडनकानिव प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया वेणुदत्तांस्तान् बालक्रीडनकानिव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्गावः तत्तोऽयं प्रकृतिस्थितम् अयाजयद्गोसवेन गोपराजं द्विजोत्तमैः
अयाजयद्गोसवेन गोपराजं द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षं सद्ययं विभुः वर्षतीन्द्रे व्रजकोपात् भग्नमानेति विह्वलः वर्षतीन्द्रे वृजकोपात् भक्तमानेदि विह्वलः वर्षतीन्द्रे वृजकोपात् भक्तमानेदि विह्वलः गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता गोत्रलीला तपने तपत्रेण त्रादो भद्रानुगृह्णदा गृह्णता गृह्णदा गोत्रलीला तपत्रेण त्रादो भद्रानुगृह्णता वर्षदीन्द्रे वृजकोपात् भक्तमानेदि विह्वलः गोत्रलीलातपत्रेण प्रादो भद्रानुगृह्णता शरच्छक्तिकरैर्मिष्टं मानयन् रजनीमुखम् गायन् कलपदं प्रेमे स्त्रीणामण्डलमण्डनः स्मरणं गोविंद गोविंद निकेत सत्गुरु महाराज की जय।